देवावूचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयन्निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरि संस्मृता त्वन्नो हिंसेत्थाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने तस्य वित्तर्धिर्विभवैर्धनदारादिसम्पदाम् वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप। इत्येतत्कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। पुनश्च गौरी देहा सा समुद्भूता यथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी। तच्छृणुष्व मयाख्यातै यथा वत्कथयामि ते। ह्रीं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये इन्द्रादिस्तुतिर्नाम चतुर्थोऽध्यायः।